लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभवत् ब्रह्मेन्द्र गंगाधराम् त्वां त्रैलोक्यकुटुम्बिनी सरसिजां वन्दे मुकुन्द प्रियाम्। ईशानां जगतोऽस्य वेङ्कटपते विष्णोः परां प्रेयसीम् तद्वक्षस्थलनित्यवासलसिकां तक्षान्ति संवर्तिनीम् पद्मालङ्कुशपारुपल्लपरुवां पद्मासनस्तां श्रियं वात्सल्याभिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। కళ్యాణోత్సవానికి వచ్చినటువంటి భక్తులకు మరియు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ద్వారా వీక్షిస్తున్నటువంటి భక్తజన సముద్రమునకు శ్రీ పద్మావతి అమ్మవారి యొక్క ఆశీస్సులు. కళ్యాణోత్సవం జరుగుతున్నంతసేపు ఒకరితో ఒకరు మాట్లాడుకోకుండా అర్చకుల వారు చేసేటువంటి విధి విధానాలను చూస్తూ స్వామివారి అమ్మవారి యొక్క అనుగ్రహానికి పాత్రులు కండి. మేము సంకల్పం చెప్తాము. మేము సంకల్పం చెప్పినప్పుడు మీరు కూడా మనస్సులోనే సంకల్పించుకుంటూ మీ యొక్క గోత్రనామములు, మీకు కావలసినటువంటి వారి యొక్క గోత్రనామములు కూడా మనస్సులోనే సంకల్పించుకొని అమ్మవారిని ప్రార్థించండి. శుక్లాంబరధరం విష్ణుం జయవన్నం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వవిఘ్నోపశాంతయే. యశోద్ధరదవక్తాక్షపారిసజ్జాపరిష్ఠితం విఘ్నం నిఘ్నం జదతం విశ్వక్షీణం సమాక్షయే. గోవింద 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 అద్య శ్రీ భగవతో మహాపురుషస్య ఆద్య బ్రహ్మణా విజయ ప్రాప్తే శ్వేతవరహాః కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమ భాతే జంబోద్వీపే భక్తవర్షే భక్తఖండే మేరోః అశ్విన్నమర్తమానే వ్యవహారకే చాంద్రమానేన ప్రభవాది సత్య సంవత్సరాణాం మధ్యే శ్రీ విశ్వావసో నామ సంవత్సరే దక్షిణాయనే హిమంత ఋతౌ పుష్యమాసే కృష్ణపక్షే సప్తమ్యాయాం వాసరస్తు స్థిరవాసరస్తాయాం హస్తానక్షత్రయుక్తాయాం శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ శ్రీ భగవతాజ్ఞాయాం భగవత్కైంకర్య రూపం శ్రీమన్నారాయణ ప్రీత్యర్థం శ్రీభోగ శ్రీనివాస సమేత శ్రీ పద్మావతి దివ్య శ్రీచరణారవిందయోః రాజరాష్ట్ర అభివృద్ధ్యర్థం లోకక్షేమాభివృద్ధ్యర్థం సర్వేషాం మహాజనానాం క్షేమశ్రైరవీర్యవిజయాైరారోగ్య అష్ట ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థకామమోక్ష చతుర్విలబల పురుషార్థసిద్ధ్యర్థం ఇష్టకామ్యార్థసిద్ధ్యర్థం మనోవాంఛతాబలపున్నబలసిద్ధ్యర్థం రాజద్వారి సర్వకార్యానుకూలసిద్ధ్యర్థం శ్రీపద్మావతి పరిపూర్ణకటాక్షసిద్ధ్యర్థం శ్రీపద్మావతి దివ్య శ్రీచరణారవిందయోః ప్రాతకాల కళ్యాణోత్సవాంగ ఆచార్యముఖేన కారయిష్యే इति संकल्प्य श्री गुरुभ्यो नमः। श्री श्रीवत्सांकितं हृदि भावयामि। भक्तजनों, भागवत प्रियों, दर्शकों एवं श्रोताओं, आज के पुण्य अवसर पर सप्तमी ऊपर अष्टमी के शुभ अवसर पर मंदवासर एवं हस्ता नक्षत्र के पुण्य संयोग में यह कैंकर्य
श्री पद्मावती देवी के दिव्य मंदिर प्रांगण में भगवान वेंकटेश्वर स्वामी तथा माता पद्मावती को समर्पित किया जा रहा है। मातर्नमामि कमले कमलायत सुलोचने श्री विष्णु हृत कमलस्ते पद्मावती नमोस्तुते। जो भगवती कमला है, साक्षात लक्ष्मी स्वरूपिणी है, वैसे दिव्य स्वरूपिणी माता श्री महाराज्ञी पद्मावती देवी यहाँ इस दिव्य क्षेत्र की अधिष्ठात्री के रूप में शुकपुरी ग्राम में यहाँ पर निवास कर रही है। शुकपुरी जो गांव है वह तिरचानूर के नाम से आधुनिक काल में प्रसिद्ध है। वैसे दिव्य क्षेत्र में भगवती श्री महालक्ष्मी वीरलक्ष्मी के रूप में पद्म सरोवर में पद्म में आविर्भाव हुई थी। भगवती विशेष अलंकरणों के साथ पद्मों को धारण किए, पुष्प भरित मुकुट को धारण किए हमें दर्शन दे रही हैं। उन माता से विवाह हेतु भगवान स्वयं साक्षात नारायण नमो देवादिदेवाय वेंकटेशाय श्रांगिणे शेषाचल निवासाय श्रीनिवासाय ते नमः। जो भगवान शेषाचल के निवासी हैं, जो इन शेषाचल के दिव्य गिरियों एवं वन के श्रृंखलाओं के विशेष अधिष्ठान देवता जो माने गए हैं, वैसे दिव्य स्वरूप भगवान श्री महाविष्णु स्वरूप श्री वेंकटेश्वर बालाजी यहाँ पर वर के रूप में विराज रहे हैं। जो भगवान वनमाली गदीशांगी शंकी चक्री चनंदकी श्रीमन्नारायणो विष्णु वासुदेवोभिरक्षतु। जो भगवान वासुदेव हैं, जो साक्षात नारायण रूप हैं, वह प्रभु शंख चक्र वरद एवं कटिमुद्राओं के साथ इस विशेष आसन पर वर के रूप में विराज रहे हैं। श्रीवत्सादि मणियों को धारण किए माता श्री महालक्ष्मी से अंकित विशेष आभूषण को धारण किए हमें दर्शन दे रहे हैं। भगवान जो आर्ता विषन्ना शिथिलाश्च बीता घोरेषु च व्याधिषु वर्तमाना संकीर्त्य नारायण शब्द मात्रम विमुक्त दुक्खा सुखिनो भवन्ति। जो भगवान नारायण जो श्रीनिवास हैं, उनके स्मरण करने से जो भी पाप है वह धुल जाते हैं। वैसे ही कैसे भी अवस्था में हो, आर्ता विषन्ना शिथिलाश्च बीता घोरेषु च व्याधिषु वर्तमाना, कैसे भी अवस्था में हो, व्याधि की स्थिति हो या घोर अवस्था हो या चौर्य कार्य हुआ हो, वैसे स्थिति में भगवान का नाम स्मरण करने मात्र से नारायणा, ऐसे भगवान को पुकारने मात्र से भगवान प्रसन्न होते हुए हम भक्तों की रक्षा हेतु आर्तत्राण परायण स्वरूप बनकर हम भक्तों के लिए आविर्भाव होते हैं। वैसे ही जैसे जब भगवान श्री नारायण जो हैं विशेष रूपों को धारण किए बारंबार अवतार लेते हुए अपने भक्तों की रक्षा करते हैं, वैसे ही हम भक्तजनों के लिए भी विशेष रूप से यहाँ इस कलियुग काल में कलियुग के दोषों से निवारण देने हेतु यहाँ पर दिव्य क्षेत्र में भगवान आविर्भाव हुए हैं श्री वेंकटेश्वर स्वामी के रूप में। इन ब्रह्मतेन पुनीमहे उभाभ्या अन्देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः तया मदन्तः सधमाद्येषु वयग्स्यामपतयोरयीनां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीतां बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे। यः पावमानीरध्येति ऋषिभिः संभृतगं रसं सर्पगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संभृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं
पावमानी स्वस्त्ययनीः सुदुघा हि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघा हि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सहमा पुनातु सोमस्वस्त्या वरुणः समीच्य यमो राजा अप्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं षण्णो अस्तु द्विपदे षञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। ध्रुवां वै ऋक्ष्यमाणां यज्ञः अन्वितिरिच्यते यज्ञं यजमानः यजमानं प्रजा इति प्राजाः ध्रुवाम् आप्यायमानामित्याप्यायमानां यज्ञः अनु एति प्यायते यज्ञं यजमानः यजमानं प्रजा इति प्राजाः एति प्यायतां ध्रुवा घृतेन इति आह ध्रुवाम् एव एति प्याययति ताम् आप्यायमानामित्याप्यायमानां यज्ञः अनु एति प्यायते यज्ञं यजमानः यजमानं प्रजा इति प्राजाः प्रजापतेरिति प्रजापतेः विभानिति विभान् नाम लोकः तस्मिन् त्वा दधामि सः यजमानेन इति आह अयं वै प्रजापतेरिति प्रजापतेः विभानिति विभान् नाम लोकः तस्मिन् एव एनं दधाति सः यजमानेन इच्यते इव वै एतत् यत् यजते यत् यजमानभागमिति यजमानभागं प्राश्नातीति प्राश्नाति आत्मानम् एव प्रीणाति एतावान् वै यज्ञः यावान् यजमानभाग इति यजमानभागः यज्ञः यजमानः यत् यजमानभागमिति यजमानभागं प्राश्नातीति प्राश्नाति यज्ञे एव यज्ञं प्रतीति स्थापयति एतत् वै सूयवसमिति सूयवसं सोदकमिति स उदकं यत् बर्हिः च आपः च एतत् यजमानस्य आयतनमित्या आयतनं यत् वेदिः यत् पूर्णपात्रमिति पूर्णपात्रम् अन्तर्वेदीत्यन्तः वेदी निनयतीति निनयति स्वे एव आयतन इत्या आयतने सूयवसमिति सूयवसं सोदकमिति स उदकं कुरुते सत् असि सत् मे भूयाः इति आह आपः वै यज्ञः आपः अमृतम् यज्ञम् एव अमृतम् आत्मन् धत्ते सत्त्वानि वै भूतानि व्रतम् उपयन्तमित्युपयन्तम् अनु उपेति यन्ति प्राच्याम् इषि देवाः ऋत्विजः मार्जयन्ताम् इति आह एषः वै दर्शपूर्णमासयोरिति दर्शपूर्णमासयोः अवभृथ इत्यवभृतः यानि एव एनं भूतानि व्रतम् उपयन्तमित्युपयन्तम् अनुपयन्तीत्यनु उपयन्ति तैः एव सः अवभृतमित्यवभृतम् अवेति एति विष्णुमुख इति विष्णुमुखः वै देवाः छन्दोभिरिति छन्दःभिः इमान् लोकान् अनपजय्यमित्यनपजय्यम् अभीति अजयन् यत् विष्णुक्रमानिति विष्णुक्रमान्
क्रमते विष्णुः एव भूत्वा यजमानः छन्दोभिरिति छन्दःभिः इमान् लोकान् अनपजय्यमित्यनपजय्यम् अभीति जयति विष्णोः क्रमः असि अभिमाति हेत्यभिमातिः इति आह गायत्री वै पृथिवी त्रैष्टुभम् अन्तरिक्षम् जागति द्यौः आनुष्टुभिरित्यानुस्तुभिः दिशः छन्दोभिरिति छन्दःभिः एव इमान् लोकान् यथा पूर्वमिति यथा पूर्वम् अभीति जयति अगन्वा सुवः सुवः अगन्वा इति आह सुवर्गमिति सुवहागम् एव लोकम् एति सन्दृश इति सन्दृशः ते एमाच्छित्सि यत् ते एतपः तस्मै ते एमा एति वृक्षि इति आह यथा यजुरिति यथा यजुः एव एतत् सुभूरिति सुभूः असि श्रेष्ठः रश्मीनाम् आयुर्धा इत्यायुः धाः असि आयुः मे एधेहि इति आह आशिषमित्या आशिषम् एव एताम् एति शास्ते एप्रेति वै एषः अस्मात् लोकात् च्यवते एयः विष्णुक्रमानिति विष्णुक्रमान् क्रमते सुवर्गायेति सुवहागाय हि लोकाय विष्णुक्रमा इति विष्णुक्रमाः क्रम्यन्ते ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति सः तु वै विष्णुक्रमानिति विष्णुक्रमान् क्रमेत यः इमान् लोकान् भ्रातृव्यस्य संविद्येति संविद्य पुनः इमं लोकम् प्रत्यवरोहेदिति प्रति अवरोहेत् इति एषः वै अस्य लोकस्य प्रत्यवरोह इति प्रति अवरोहः यत् आह इदम् अहम् अमुं भ्रातृव्यम् आभ्यः दिग्भ्य इति दिक्भ्यः अस्यै दिवः इति इमान् एव लोकान् भ्रातृव्यस्य संविद्येति संविद्य पुनः इमं लोकं प्रत्यवरोहतीति प्रति अवरोहति समिति ज्योतिषा अभूवम् इति आह अस्मिन् एव लोके प्रतीति तिष्ठति ऐन्द्रीम् आवृतमित्या आवृतम् अन्वावर्त इत्यनो आवर्ते इति आह असौ वै आदित्यः इन्द्रः तस्य एव आवृतमित्या आवृतम् अन्विति पर्यावर्तत इति परि आवर्तते दक्षिणा पर्यावर्तत इति परि आवर्तते स्वम् एव वीर्यम् अन्विति पर्यावर्तत इति परि आवर्तते तस्मात् दक्षिणः अर्धः आत्मनः वीर्यावत्तर इति वीर्यावत् तरः अथो इति आदित्यस्य एव आवृतमित्या आवृतम् अन्विति पर्यावर्तत इति परि आवर्तते समिति अहम् प्रजयेति प्राजया समिति मया प्रजेति प्राजा इति आह आशिषमित्या आशिषम् एव एताम् एति शास्ते समिद्ध इति समिद्धः अग्ने मे एदीदिः समेद्धेति सम् एद्धा ते अग्ने एदीद्यासम् इति आह यथा यजुरिति यथा यजुः एव एतत् वसुमानिति वसुमान् यज्ञः असीयान् भूयासम् इति आह आशिषमित्या आशिषम् एव एताम् एति शास्ते बहु वै गार्हपत्यस्येति गार्हपत्यस्य अन्ते मिश्रम् इवाचर्यते अग्निपावमानीभ्यामित्या अग्निपावमानीभ्याम् गार्हपत्यमिति गार्हपत्यम् उपेति तिष्ठते पुनाति एव अग्निम् पुनीते आत्मानं द्वाभ्याम् प्रतिष्ठित्य इति प्रतिष्ठित्यै अग्ने गृहपत इति गृहपते इति आह यथा यजुरिति यथा यजुः एव एतत् शतं हिमा आह इति आह शतं त्वा हेमन्तान् इन्धिषीया इति वाव एतत् आह पुत्रस्य नाम गृह्णाति अन्नादमित्यन्नादम् एव एनं करोति ताम् आशिषमित्या आशिषम् एति शासे एतन्तवे ज्योतिष्पतिम् इति ब्रूयात् यस्य पुत्रः अजातः स्यात् तेजस्वी एव अस्य ब्रह्मवर्चसीति ब्रह्मवर्चसी पुत्रः जायते
ताम् आशिषमित्या आशिषम् एति शासे अमुष्मै ज्योतिष्पतिम् इति ब्रूयात् यस्य पुत्रः जातः स्यात् तेजः एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं दधाति यः वै यज्ञं प्रयुज्येति प्रायुज्य न विमुञ्चतीति विमुञ्चति अप्रतिष्ठान इत्यप्रतिष्ठानः वै सः भवति कः त्वा आयुनक्ति सः त्वा आवीति मुञ्चतो इति आह प्रजापतिरिति प्रजापतिः वै कः प्रजापतिनेति प्रजापतिना एव एनं युनक्ति प्रजापतिनेति प्रजापतिना आवीति मुञ्चति प्रतिष्ठित्य इति प्रतिष्ठित्य ईश्वरं वै व्रतम् अविसृष्टमित्यविसृष्टं प्रदः इति प्रादहः अग्ने व्रतपत इति व्रतपते व्रतम् अचारिषम् इति आह व्रतम् एव वीति सृजते एषान्त्यै अप्रदाहायेत्यप्रदाहाय पराङ् बाबा यज्ञः एति नानीति वर्तते पुनः यः वै यज्ञस्य पुनरालम्भमिति पुनः आलम्भं विद्वान् यजते तम् अभिनीति वर्तते यज्ञः बभूव सः एति बभूव इति आह एषः वै यज्ञस्य पुनरालम्भ इति पुनः आलम्भः तेन एव एनं पुनः एति लभते अनवरुद्धेत्यनवरुद्ध वै एतस्य विराडिति विराट् यः आहिताग्निरित्याहिता अग्निः सन् असभः पशवः खलु वै ब्राह्मणस्य सभा इष्ट्वा प्राङ् उत्क्रम्येत्युत्क्रम्य ब्रूयात् गोमानिति गोमान् अग्ने अभिमानित्यभिमान् अश्वी यज्ञः इति अवेति सभां रुन्धे प्रेति सहस्रं पशून् आप्नोति एति अस्या प्रजायामिति प्रजायां वाजी जायते देवा सवितः प्रेति सुवा यज्ञम् प्रेति सुवा यज्ञपतिमिति यज्ञपतिं भगाया दिव्यः गन्धर्वः केतपूरिति केतपूः केतं नः पुनातु वाचः पतिः वाचम् अद्य स्वदाति नः इन्द्रस्य वज्रः असि वार्त्रघ्न इति वार्त्राघ्नः त्वया अयम् वृत्रं वध्यात् वाजस्य नो प्रसव इति प्रसवे मातरं महीम् अदितिं नाम वचसा करामहे यस्याम् इदं विश्वं भुवनम् आविवेशेत्य आविवेश तस्यां नः देवः सविता धर्मा साविशत् अप्स्वित्यपुसु अन्तः अमृतम् अप्स्वित्यपुसु भेषजम् अपाम् उत प्रशस्तिष्विति प्राशस्तिषु अश्वा आह भवथा वाजिनः वायुः वा त्वा मनुः वा त्वा गन्धर्वाः सप्तविंशतिरिति सप्तविंशतिः ते अग्रे अश्वम् आयुञ्जन् ते अस्मिन् जवम् एति अदधुः अपां नपात् आशु हेमन्नित्याशु हेमन् यः ऊर्मिः ककुत्मानिति ककुत्मान् प्रतूर्तिरिति प्रतूर्तिः वाजसातम इति वाजासातमः तेन अयं वाजं सेत् विष्णोः क्रमः असि विष्णोः क्रान्तम् असि विष्णोः विक्रान्तमिति विक्रान्तम् असि अङ्कौ ण्यङ्कापिति नि अङ्कौ अभितः रथं यौ ध्वान्तम् वाताग्रमिति वाता अग्रम् अन्विति सञ्चरन्ताविति संचरन्तौ दूरे हेतिरिति दूरे हेतिः इन्द्रियावानिति इन्द्रियावान् पतत्री ते नः अग्नयः पप्रयः पारयन्तु देवस्य अहं सवितुः प्रसव इति प्रसवे बृहस्पतिना वाजजितेति वाजाजिता वाजं जेषं देवस्य अहं सवितुः प्रसव इति प्रसवे बृहस्पतिना वाजजितेति वाजाजिता परिशिष्ठं नाकं मृहेयम् इन्द्राय इन्द्रं वाजं जापयत इन्द्रः
वाजम् अजयित अश्वाजनीत्यश्वा अजनि वाजिनी वाजेषु वाजिनी वतीति वाजिनी वती अश्वान् समत्स्विति समत् सो वाजया अर्वा असि सप्तिः असि वाजी असि वाजिनः वाजम् धावत मरुताम् प्रसव इति प्रासवे जयता वीति योजना मिमिध्वम् अध्वनः स्कभ्नीता काष्ठाम् गच्छत वाजे वाज इति वाजे अवता वाजिनः नः धनेषु विप्राः अमृताः ऋतज्ञा इत्यर्थाज्ञाः अस्य मध्वः पिबता मादयध्वम् तृप्ताः याता पथिभिरिति पथिभिः देवयानैरिति देवयानैः ते नः अर्वन्तः हवनश्रुत इति हवनश्रुतः हवम् विश्वे शृण्वन्तो वाजिनः मितद्रव इति मितद्रवः सहस्रसा इति सहस्रसाः मेधसातेति मेधसाता असनिष्यवः महः ये रत्नम् समिथेष्विति सम् इथेषु जभ्रिरे शं नः भवन्तो वाजिनः हवेषु देवतातेति देवताता मितद्रव इति मितद्रवः स्वर्गा इति सु अर्काः जम्भयन्तः अहिं वृकं रक्षागुंसे सनेमि अस्मत् युयवन् अमीवाः एषः स्यः वाजी क्षिपणिं तुरन्यति ग्रीवाया अम्पद्धः अपि कक्ष इत्यपि कक्षे आसनीकर्तुम् दधिक्रा इति दधिक्राः अन्विति सन्तवि इत्वदिति सन्तवि इत्वते पथा अंकागंसि अन्विति आपणीफनदित्या आपणीफनते उत स्मा अस्याद्रवतः तुरन्यतः पर्णं न वेः अन्विति वाति प्रगर्धिन इति प्रगर्धिनः शेनस्य इव ध्रजतः अंकसम् परीति दधिक्रावण्ण इति दधिक्रावण्णः सह ऊर्जा तरित्रतः एति मा आवाजस्य प्रसव इति प्रसवः जगम्यात् एति द्यावा पृथिवी इति द्यावा पृथिवी विश्वशम्भो इति विश्वशम्भो एति मा आगन्ता पितरा मातरा च एति मा सोमः अमृतत्वायेत्यमृतत्वाय गम्यात् वाजिनः वाजजित इति वाजाजितः वाजम् सरिष्यन्तः वाजम् जेष्यन्तः बृहस्पतेः भागम् अवेति जिघ्रता वाजिनः वाजजित इति वाजाजितः वाजम् ससर्वागं सह वाजम् जिगिवागं सह बृहस्पतेः भागे नीति मृग्भम् इयं वः सा सद्या सन्धेति सन्ध अभूत् याम् इन्द्रेण समधध्वमिति सम् अधध्वम् अजीजिपत वनस्पतयः इन्द्रम् वाचम् पीति मुच्यध्वम् क्षत्रस्य उल्बम् असि क्षत्रस्य योनिः असि जाये एति इहि सुवः रोहा वा हि सुवः अहन्नौ उभयोः सुवः रोक्ष्यामि वाजः च प्रसव इति प्रसवः च अपिज इत्यपिजः च क्रतुः च सुवः च मूर्धा च व्यश्निय इति वि अश्नियः च आन्त्यायनः च अन्त्यः च भुवनः च भुवनः च अधिपतिरित्यधिपतिः च आयुः यज्ञेन कल्पता प्राण इति प्राणः यज्ञेन कल्पता अपान इत्यपानः यज्ञेन कल्पता यान इति वि अनः यज्ञेन कल्पता चक्षुः यज्ञेन कल्पता श्रोत्रं यज्ञेन कल्पता मनः यज्ञेन कल्पता वाक् यज्ञेन कल्पता आत्मा यज्ञेन कल्पता यज्ञः यज्ञेन कल्पता सुवः देवान् अगन्मा अमृता आह अभूमा प्रजापतेरिति प्रजापतेः प्रजा इति प्राजाः अभूमा समिति अहं प्रजयेति प्राजया समिति मया प्रजेति प्राजा समिति अहं राजः पोषेण समिति मया राजः पोषः अन्नाय त्वा अन्नाद्यायेत्यन्न अद्याय त्वा वाजाय त्वा वाजजित्याय इति वाजाजित्यायै त्वा अमृतम् असि पुष्टिः असि प्रजननमिति प्रजननम् असि
वाजस्य इमं प्रसव इति प्रासवः सुषुवे अग्रे सोमं वाजानम् ओषधीषु अप्स्वित्यपोसुताः अस्मभ्यमित्यस्माभ्यम् मधुमतीरिति मधुमतीः भवन्तु वयं राष्ट्रे जाग्रियाम पुरोहिता इति पुरोहिताः वाजस्य इदं प्रसव इति प्रासवः एति बभूव इमा च विश्वा भुवनानि सर्वतः सह विराजमिति विराजं परीति एति प्रजानन्निति प्रजानन् प्रजामिति प्रजां पुष्टिं वर्धयमानः अस्मे इति वाजस्य इमा प्रसव इति प्रसवः शिशिर्ये दिवम् इमा च विश्वा भुवनानि सम्राडिति सम्राट् अदित्सन्तं दापयतु प्रजानन्निति प्रजानन् रजिं च नः सर्ववीरामिति सर्ववीराम्नीति यच्छतु अग्ने अच्छा वद इह नः प्रतीति नः सुमना इति सुमना आह भवा प्रेति नः यच्छ भुवः पते धनदा इति धनदाः असि नः त्वं प्रेति नः यच्छतु अर्यमा प्रेति भगः प्रेति बृहस्पतिः प्रेति देवाः प्रेति उता सून्दृता प्रेति वाक् देवी ददातु नः अर्यमणं बृहस्पतिम् इन्द्रं दानाय चोदय वाचं विष्णुं सरस्वतीं सवितारं च वाजिनं सोमं राजानं वरुणम् अग्निम् अन्वारभामः इत्यनो आरभामहे आदित्यान् विष्णुं सूर्यं ब्रह्माणं च बृहस्पतिं देवस्य त्वा सवितुः प्रसव इति प्रसवे अश्विनोः बाहुभ्यामिति बाहुभ्यां पूष्णः हस्ताभ्यां सरस्वत्यै वाचः यन्तुः यन्त्रेण अग्नेः त्वा साम्राज्येनेति साम्राज्येन अभीति सिञ्चामि इन्द्रस्य बृहस्पतेः त्वा साम्राज्येनेति साम्राज्येन अभीति सिञ्चामि अग्निः एका अक्षरेणेत्येका अक्षरेण वाचम् उदिति अजयत् अश्विनौ उद्व्यक्षरेणेति द्वि अक्षरेण प्राणापानाविति प्राण अपानौ उदिति अजयता विष्णुः त्र्यक्षरेणेति त्रि अक्षरेण त्रीन् लोकान् उदिति अजयत् सोमः चतुरक्षरेणेति चतुः अक्षरेण चतुष्पद इति चतुः पदः पशून् उदिति अजयत् पूषा पञ्च अक्षरेणेति पञ्च अक्षरेण पङ्क्तिम् उदिति अजयत् धाता षडक्षरेणेति षट् अक्षरेण षट् ऋतून् उदिति अजयत् मरुतः सप्ताक्षरेणेति सप्त अक्षरेण सप्तपदामिति सप्तपदा शक्वरीम् उदिति अजयन् बृहस्पतिः अष्टाक्षरेणेत्यष्टा अक्षरेण गायत्रीम् उदिति अजयत् मित्रः नव अक्षरेणेति नव अक्षरेण त्रिवृतमिति त्रिवृतम् स्तोमम् उदिति अजयत् वरुणः दश अक्षरेणेति दश अक्षरेण विराजमिति विराजम् उदिति अजयत् इन्द्रः एकादशाक्षरेणेत्येकादश अक्षरेण त्रिष्टुभम् उदिति अजयत् विश्वे देवाः द्वादशाक्षरेणेति द्वादश अक्षरेण जगतीम् उदिति अजयन् वसवः त्रयोदशाक्षरेणेति त्रयोदश अक्षरेण त्रयोदशमिति त्रयः दशम् स्तोमम् उदिति अजयन् रुद्राः चतुर्दशाक्षरेणेति चतुर्दश अक्षरेण चतुर्दशमिति चतुर्दशम् स्तोमम् उदिति अजयन् आदित्याः पञ्चदशाक्षरेणेति पञ्चदश अक्षरेण पञ्चदशमिति पञ्चदशम् स्तोमम् उदिति अजयन् अदितिः षोडशाक्षरेणेति षोडश अक्षरेण षोडशम् स्तोमम् उदिति अजयत् प्रजापतिरिति प्रजापतिः सप्तदशाक्षरेणेति सप्तदश अक्षरेण सप्तदशमिति सप्तदशम् स्तोमम् उदिति अजयत् उपयाम गृहीत इत्युपयाम गृहीतः असि नृषदमिति नृसदम् त्वा
दृषदमिति द्रुसदम् भुवनसदमिति भुवनासदम् इन्द्रायाजुष्टम् गृह्णामि एषः ते योनिः इन्द्राय त्वा उपयाम गृहीत इत्युपयाम गृहीतः असि अप्सुषदमित्यप्सु सदम् त्वा घृतसदमिति घृतासदम् व्योमसदमिति व्योमासदम् इन्द्रायाजुष्टम् गृह्णामि एषः ते योनिः इन्द्राय त्वा उपयाम गृहीत इत्युपयाम गृहीतः असि पृथिविषदमिति पृथिवी सदम् त्वा अन्तरिक्षसदमित्यन्तरिक्षसदम् नाकसदमिति नाकासदम् इन्द्रायाजुष्टम् गृह्णामि एषः ते योनिः इन्द्राय त्वा ये ग्रहाः पञ्चजनीना इति पञ्चजनीना आह येषाम् तिस्रः परमजा इति परमजाः दैव्यः कोशः समुब्जित इति समुब्जितः तेषाम् विशिप्रियाणामिति विशिप्रियाणाम् इषम् ऊर्जम् समिति अग्रभीम् एषः ते योनिः इन्द्राय त्वा अपाम् रसम् उद्वयसमित्युत वयसम् सूर्यरश्मिमिति सूर्यरश्मिम् समाभृतमिति समाभृतम् अपाम् रसस्यायः रसः तम् वः गृह्णामि उत्तममित्युत्तमम् एषः ते योनिः इन्द्राय त्वा अया विष्ठा इति विस्थाः जनयन् कर्पराणि सह हि घृणिः उरुः वराय गातुः सह प्रति उदिति ऐत् धरुणः मध्वः अग्रम् स्वायाम् यत् तनुवाम् तनूम् ऐरयत ऐरयत उपयाम गृहीत इत्युपयाम गृहीतः असि प्रजापतय इति प्रजापतये त्वा जुष्टम् गृह्णामि एषः ते योनिः प्रजापतय इति प्रजापतये त्वा अन्विति अह मासा आह अन्विति इत वनानि अन्विति ओषधीः अन्विति पर्वतासः अन्विति इन्द्रम् रोदसी इति वावशाने इति अन्विति आपः अजिहत जायमानम् अन्विति ते दायि महे इन्द्रियाय सत्रा ते विश्वम् अन्विति वृत्रहत्य इति वृत्राहत्ये अन्विति क्षत्रम् अन्विति सहः यजत्र इन्द्रादेवेभिः अन्विति ते नृशस्य इति नृसस्य इन्द्राणीम् आसु नारिषु सुपत्नीमिति सुपत्नीम् अहम् अश्रवम् न हि अस्याः अपरम् च न जरसा मरते पतिः न अहम् इन्द्राणीरारण सख्युः वृषाकपेरिति वृषाकपेः ऋते यस्या इदम् अप्यम् हविः प्रियम् देवेषु गच्छति यः जातः एव प्रथमः मनस्वान् देवः देवान् क्रतुना पर्यभूषदिति परि अभूषत् यस्या शुष्मात् रोदसी इति अभ्यसेता नृम्णस्य मह्ना सह जना सह इन्द्रः एति ते महः इन्द्र ऊती उग्र समन्यव इति समन्यवः यत् समरन्तेति समरन्ता सेनाः पताति दिद्युत् नर्यस्य बाहुवोः माते सोमङ्ग्राजानं वरुणाः अग्निमन्वारवामहे आदित्यं विष्णुं सूर्यं ब्रह्माणाञ्च आरोहन् इतये तव होधारो होहन् दिवपृष्ठाः नियारो होहन्
भूर्भुर्जयो याथा उद्यामंगिरा आसो या आयो आरोहान आरोहान ओह ये अग्ने महाये स्वाहा धानाय समधीमाय आयिडे स्वाही माहे वृषन् ध्यावा होत्रा यावो धानाय समधीमाय आयिडाय स्वाहाय माहे वारुषान् द्यावात्रा यावो वाहि वो हाये धन्वेवा इति मनो वच ब्रह्मे दिवेर्तत पारी विश्वा निकाव्या नायमिच्छक्रौ वा भुवात् ओ प्रत्यग्ने होय आरसाराये श्रोनाहि वाहि स्वाता पारि या तो धाना सरक्षासो भालां नियब्जावो त्वामग्ने त्वामग्नाये वासंगृहा रुद्रांगादि तीयांगुता इजासो वा ध्वारंजनम मनुजातां घृतपुरुषम् इडाभा वो ये डाह पुरोह त्वादाशिवां वचाये आरीराग्नाये तावस्विदा तो दस्ये वसरन होय महा होये स्यो या ओह ई पुरुत्वाधा शिवां वो छे आरायिरा आरिराग्नये तावस्वाइदा तोदस्ये वसर नयो हाजी हिम्माये स्यो या ओह पुरुत्वादा शिवां वो
स्वाहा दोदास्यायव चारणाय मास्या ये शिवांवो से हरिरग्राहि तावा स्वाहा तोधा स्यायव चारणाय मास्या पुरत्वा धासिवां वोचे हाव हा ओ हो हा वो वा हरिरग्ने तपस्विता हा ओ हा वो वा तोदस्ये वसरन आ हा ओ हा वो वा ये मास्या प्रहोत्रे प्रियं वच अग्नया राता बृहत् विवाञ्जोति शिभाये भ्राता नावे दासे प्रत्रायिपो वियं वाचाः अग्नाये भरतावृहात् विपाञ्जोताय शेभि भ्राताय नावे यो हाये अग्ने वाजास्य गोमातो वा ईशानस्सा आसो याहो अस्मायि दे जातवेदो माहि श्रावो वा श्रधिया ये हिया ओ ये ना अग्ने जिष्टो ध्वरा अग्ने वाजस्य गोहिं मातो हायि ईशानस्सा आसोयाहो अस्मे दायि जाता वेदा माहि श्रावो हायिवो आयप्रबोधं प्रभानाभान् सम्भान् तेजस्वनाथपग्रस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
अस्मभ्यमित्यस्मा दत्रम् अस्ति अस्मभ्यमित्यस्माभ्यम् तत् हर्यश्वेति हरि अश्वा प्रेति यन्धि प्रदातारमिति प्रदातारम् हवामहे इन्द्रम् एति हविषा वयम् उभा हि हस्ता वसुना प्रणस्व प्रेति यच्छ दक्षिणात् एति उता सव्यात् प्रदातेति प्रदाता वज्री वृषभः तुराशाट् शुष्मी राजा वृत्रहेति वृत्रः सोमपावेति सोमपाव अस्मिन् यज्ञे बर्हिषि एति निषद्येति निसद्य अथ भव यजमानाय शम्योः इन्द्रः सुत्रामेति सुत्रामेति सूत्रामा स्ववानिति स्वावान् यो दीक्षामतिरेजयति सप्ताहम् प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा ఉనికి ఇంటి చెలువపు రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నెని రాశి కూటమి కలిగిన రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నెని రాశి కూటమి కలిగిన రాశి ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ
ॐ नमो नारायणाय